वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृताचार्यः अहमस्मि। अद्य नागेश भट्ट विरचित लघुमंजूषायां धात्वर्थ निरूपणे प्रथमः पाठ्यांशः मया अद्य अध्याप्यते। तस्मिंश्च धात्वर्थ निरूपणे अध सकल शब्द मूलभूत इत्यादि ग्रंथादारभ्य शिष्य शब्दात् तदापत्तेश्च इत्यन्यत्र विस्तरः इति पंक्ति पर्यन्तं यः भागः वर्तते सः भागः मया इदानीम् अध्याप्यते। अस्मिन् पाठ्यांशे ये मुख्याः अंशाः वर्तन्ते ते संक्षेपेण मया विव्रियन्ते। लघुमंजूषायां धात्वर्थ निरूपणे इदं प्रथमवाक्यं वर्तते। अथ सकल शब्द मूलभूतत्वात् धात्वर्थो निरूप्यते इति। अस्य वाक्यस्य कः अभिप्रायः इति अनन्तरं मया विवरणं क्रियते। तत्र फलानुकूलो यत्नसहितो व्यापारो धात्वर्थः इति सिद्धान्तः इति नागेशोक्तिः वर्तते। फले व्यापारे च उभयत्र धातोः शक्तिः इति मंजूषाकाराणाम् अभिप्रायः ज्ञायते। अत्र मंडनमिश्राणां मतं निराक्रियते। तेषां मतम् एवं वर्तते, फलमात्रं धात्वर्थः व्यापारस्तु आख्यातार्थः इति मंडनमिश्राणां मतं। तच्च मतम् अत्र निराक्रियते। व्यापारः यदि आख्यातार्थः स्यात् तर्हि लह्कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रविरोधः प्रसज्यते इति अस्मिन् पाठ्यांशे निरूप्यते। एवं सकर्मकत्वं नाम किम्, अकर्मकत्वं नाम किम् इति परिष्काररूपेण अस्मिन् शास्त्रे यः विषयः प्रतिपादितः वर्तते सः विषयः निरूप्यते। तत्र मंडनमिश्राणां मते इयं सकर्मकत्वाकर्मकत्व व्यवस्था उच्छिद्येत इति तत्र दोषः प्रदर्श्यते। अनन्तरं मंडनमिश्राणां मतम् एवं वर्तते, तत्र सकर्मकत्वम् अन्यथा परिष्क्रियते। स्वयुक्त प्रत्ययार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वम् इत्यादि रीत्या, परन्तु तस्मिन् पक्षे दोषः प्रदर्श्यते। अभिधान अनभिधान व्यवस्थायाः उच्छेदः प्रसज्यते इति दोषः प्रदर्श्यते। तत्रापि मंडनमिश्रैः कर्तृकर्मणोः आक्षेप अनाक्षेपाभ्यां दोषो नास्ति इति यदुक्तं तदपि निराक्रियते।
कर्तृकर्मणोः आक्षेप अनाक्षेपपक्षे यथा जात्याक्षिप्तव्यक्तेः प्राधान्यम् एवं आश्रयस्य प्राधान्यापत्तिः भावप्रधानमाख्यातम् इति यास्कविरोधः स्यात् इति एते विषयाः अस्मिन् पाठ्यांशे निरूप्यन्ते। इदानीम् अस्य पाठ्यांशस्य उपोद्घातः मया विव्रियते। भवतां सौकर्याय अस्मिन् पाठ्यांशे ये विशेषाः वर्तन्ते ते विशेषाः संक्षेपेण मया विव्रियन्ते। अथ सकलशब्दमूलभूतत्वात् धात्वर्थो निरूप्यते इति प्रथमपङ्क्तिः नागेशोपाध्यायानां वर्तते। अनेन ग्रन्थेन धात्वर्थनिरूपणे संगतिः प्रदर्शिता वर्तते। अनन्तरं मञ्जूषावाक्यम् एवं वर्तते, तत्र फलानुकूलो यत्नसहितो व्यापारो धात्वर्थः इति सिद्धान्तः इति नागेशभट्टानां वाक्यं वर्तते मञ्जूषायां। किमुक्तं? फलानुकूलः व्यापारः धात्वर्थः इति। तत्रापि व्यापारः इत्यत्र किमुक्तं? यत्नसहितः व्यापारः इत्युक्तम्। अनेन ग्रन्थेन फले व्यापारे च उभयत्र धातोः शक्तिः, धातोः फलमप्यर्थः व्यापारोप्यर्थः। तत्रापि यः यत्नः वर्तते व्यापारान्तर्गतः कृत्याख्यः सोपि धातुनैव वाच्यः इति विषयः स्पष्टीकृतः वर्तते। अनेन ग्रन्थेन यत्नसहितो व्यापारः इत्युक्तत्वात् यत्नोपि नाम कृतिरपि धातोः अर्थः इति। एवं स्थिते फलं व्यापारश्च उभयं न धात्वर्थः, किन्तु तयोः फलमात्रं धात्वर्थः, व्यापारस्तु आख्यातार्थः इति मंडलमिश्राणां मतं वर्तते। तन्मतं निराकृतं, तन्मतं नाभिमतम् इति विषयः अत्र ध्वन्यते अनेन मञ्जूषा ग्रन्थेन। तदेव न, अपि च व्यापारमात्रं धात्वर्थः, फलन्तु कर्मप्रत्ययार्थः इति प्राचीननैयायिकमतं वर्तते। कर्मप्रत्ययः इत्युक्तौ तण्डुलं पचते इत्यादौ द्वितीया विभक्तिः, तण्डुलः पच्यते इत्यत्र कर्मतिञ्च भवति। प्राचीननैयायिकमतं व्यापार एव धात्वर्थः, फलन्तु कर्मप्रत्ययार्थः इति। तदपि मतं निराकृतमेव इति अस्माभिः भावनीयं, यतः फलानुकूलो यत्नसहितो व्यापारो धात्वर्थः इत्युक्तत्वात्। एतदेव न, फलानुकूलः व्यापारः धात्वर्थः, व्यापारानुकूला कृतिः आख्यातार्थः इति नव्यनैयायिकमतं, नव्यमीमांसकमतं च यद्वर्तते तदपि निराकृतम् इत्येव अस्माभिः मन्तव्यं, यतः फलानुकूलः यत्नसहितः व्यापारः धात्वर्थः इत्युक्तत्वात्। एवं रीत्या तानि तानि मतानि अनेन मञ्जूषा ग्रन्थेन अस्माकं नाभिमतानि
तानि निराकृतान्येव इति अस्माभिः ज्ञातव्यं। तत्र व्यापारस्य प्रत्ययार्थत्वे नाम आख्यातार्थत्वे लः कर्मणि च भावे च अकर्मकेभ्यः इति सूत्रविरोधः स्यात् इति तत्र उक्तम्। लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः, अकर्मकेभ्यः भावे कर्तरि च स्युः इति। तत्र लकारो नाम आख्यातप्रत्ययः इति स्वीकुर्मः। अनेन ग्रन्थेन अनेन सूत्रेण व्यापारस्य आख्यातार्थत्वं नैव आगच्छति इति कृत्वा मण्डनमिश्राणां मतं सूत्रविरुद्धम् इति अस्माभिः भावनीयम्। तदेव न स्वार्थ फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वं स्वार्थ फल समानाधिकरण व्यापारवाचकत्वं अकर्मकत्वम् इति या सकर्मकत्व अकर्मकत्व व्यवस्था वर्तते तस्याः उच्छेदापत्तिश्च मण्डनमिश्राणां मते इति वक्तव्यम्। यतः स्वपदेन धातुः स्वीक्रियते, यदि धात्वर्थः व्यापारः यदि न स्यात् तर्हि धात्वर्थ फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वम् इति कथं वा युज्येत। अत्रापि मण्डनमिश्र मत समर्थनाय यदि स्वयुक्त प्रत्ययार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वं स्वयुक्त प्रत्ययार्थ व्यापार समानाधिकरण फलवाचकत्वं अकर्मकत्वम् इति यदि परिष्कारः क्रियते चेत् नाम धात्वार्थेति मास्तु स्वयुक्त प्रत्ययार्थेति निवेशयामः इति यद्युच्यते तदानीं किमागतं कर्तृकर्मणोः आख्यातार्थत्वं नागतं। कर्तृकर्मणोः यदि आख्यातार्थत्वं नास्ति अभिधानं नास्ति तर्हि अनभिहिते कर्मणि कर्तरि च तत्तद्विभक्तिः अभिहिते तु न भवति इति या व्यवस्था वर्तते तस्याः उच्छेदापत्तिः दोषः। यदि कर्तृकर्मणोः आक्षेप अनाक्षेपाभ्यां न दोषः इति यदि उच्यते तर्हि जात्याक्षिप्त व्यक्तेः यथा प्राधान्यम् एवमेव व्यापारेण कर्तुः फलेन कर्मणश्च आक्षेपमुक्त्वा यदि अभिधान अनभिधान व्यवस्था समर्थ्यते तदानीं किं भवति यथा जात्याक्षिप्त व्यक्तेः प्राधान्यम् एवं व्यापारेण आक्षिप्त कर्तुः फलेन आक्षिप्त कर्मणश्च आश्रयस्य प्राधान्यापत्तिः दोषः। भावप्रधानमाख्यातमिति यास्क ग्रन्थ विरोधश्च प्रसज्येत इति एते विषयाः अस्मिन् पाठ्यांशे मया निरूप्यन्ते। लघुमञ्जूषायां धात्वर्थ निरूपणे आरम्भे नागेशभट्टेन एवमुक्तम् अथ सकल शब्द मूलभूतत्वात् धात्वर्थो निरूप्यते इति। अत्र पूर्वग्रन्थेन अस्य ग्रन्थस्य का संगतिः इति संक्षेपेण मया विव्रियते। अयि भोः अस्मिन् व्याकरणशास्त्रे अष्टौ पदार्थाः विचारिताः वर्तन्ते। तत्र शब्दद्वयं विचारितम्। एकः सिद्धः शब्दः तत् पदं वा भवतु वाक्यं वा भवतु। इदं वैयाकरण सिद्धान्ताभिमत स्फोटाभिप्रायेण इति भवद्भिः मन्तव्यम्। द्वितीयः कल्पितः शब्दः प्रकृति प्रत्ययरूपः।
शब्दद्वयं जातम्, इदानीम् अर्थद्वयम्। एकः सिद्धशब्दस्य अर्थः, अन्यः कल्पितशब्दस्य अर्थः। अर्धद्वयं च जातम्, आहत्य चतुष्टयम् आगतम्। इदानीं शब्दार्थयोः सम्बन्धद्वयम्, शब्दस्य अर्थस्य च द्वौ सम्बन्धौ, एकः योग्यता, अपरः कार्यकारणभावः। एवञ्च आहत्य षट् पदार्थाः आगताः, शब्दद्वयम्, अर्थद्वयं, शब्दार्थयोः सम्बन्धद्वयम् इति। अन्ततः अन्ते प्रयोजनद्वयम् अस्य शास्त्रस्य वर्तते। एकं प्रयोजनम् अर्थबोधः, अपरं प्रयोजनं धर्मः। धर्मः इत्युक्तौ परमपुरुषार्थः, मोक्षः इत्यपि अस्माभिः स्वीकर्तुं शक्यते। एवञ्च शब्दद्वयम्, अर्थद्वयं, शब्दार्थयोः सम्बन्धद्वयं, प्रयोजनद्वयम् इति आहत्य अष्टौ पदार्थाः विचारिता वर्तन्ते अस्मिन् व्याकरणशास्त्रे अथवा अस्मिन् लघुमञ्जूषा ग्रन्थे। अत्र अथ सकलशब्दमूलभूतत्वात् धात्वर्थो निरूप्यते इति मञ्जूषा वाक्यं वर्तते। अथ इत्यस्य अनन्तरम् इत्यर्थः। कस्य अनन्तरं? पदार्थ षट्क निरूपणानन्तरं। तत्र शब्दद्वये एकः विषयः अस्ति, कल्पितः शब्दः। अर्थद्वये एकः विषयः अस्ति, कल्पितशब्दार्थः। कल्पितशब्द तदर्थ अतिरिक्तं यत् पदार्थ षट्कं तत् इतः प्राक् निरूपितं, तन्निरूपणानन्तरम् इदानीं निरूपणीयं किं वर्तते? द्वयं वर्तते। एकः कल्पितशब्दः, अपरः कल्पितशब्दार्थः। एवञ्च तदुभयातिरिक्त पदार्थ षट्क निरूपणानन्तरम् अधा इत्यस्य अर्थः। इदानीं शिष्टं किम्? कल्पितशब्दः, कल्पितशब्दस्य अर्थश्च तत् निरूप्यते इति। तत् नाम किं? धात्वर्थः। कल्पितः शब्दः प्रकृतिप्रत्ययरूपः। प्रकृतिः इत्युक्तौ धातुः भवति, प्रत्ययः इत्युक्तौ तिङादिप्रत्ययः भवति। तत्र प्रकृतिप्रत्यय विषयेपि धातुरूपप्रकृतिः प्रथमतः निरूप्यते। कुतः इत्युक्तौ सकलशब्दमूलभूतत्वात् इति। सकलशब्दानां मूलभूतः धातुः भवति। अतः प्रथमतः धात्वर्थः निरूप्यते। तत्र सर्वाणि नामानि धातुजानि इति यः सिद्धान्तः वर्तते, तद्रीत्या सकलशब्दमूलभूतः धातुः इति अस्माभिः मन्तव्यम्। अतः प्रथमतः धात्वर्थः अस्मिन् ग्रन्थे निरूप्यते इति पूर्वग्रन्थेन साकं धात्वर्थनिरूपणात्मकस्य अस्य ग्रन्थस्य संगतिरपि प्रदर्शिता इति भवद्भिः मन्तव्यम्। फलानुकूलो यत्नसहितो व्यापारो धात्वर्थ इति सिद्धान्तः इति मूलग्रन्थः वर्तते। अनेन मूलग्रन्थेन फलं व्यापारः उभयमपि धात्वर्थः इति गम्यते। परन्तु मण्डनमिश्राणां मतम् एवं वर्तते,
फलमात्रं धात्वर्थः व्यापारस्तु आख्यातार्थः इति वर्तते। पचति इति प्रयोगे चैत्रस्तण्डुलं पचति इति प्रयोगे वा वैयाकरणैः पच धातोः विक्लित्तिः फलमर्थः एवं तदनुकूल व्यापारोपि अधिश्रयणादि व्यापारोपि धातोः अर्थः इति अस्माभिः उच्यते, वैयाकरणैः उच्यते। मीमांसकैकदेशिनां मंडनमिश्राणां मते तु विक्लित्तिरूप फलमात्रं धात्वर्थः पच धातोः अर्थः तदनुकूलः व्यापारः पचति इत्यत्र तिङ् प्रत्ययस्य अर्थः आख्यात प्रत्ययस्य अर्थः इति तेषां मतं वर्तते। तदेकं मतम् अपि च व्यापारमात्रं धात्वर्थः फलन्तु कर्म प्रत्ययार्थः इति जरन्नैयायिकमतं च वर्तते। प्राचीननैयायिकमतं तेषां मते व्यापारमात्रं धात्वर्थः भवति, फलन्तु तण्डुलं पचति इत्यादौ द्वितीया विभक्तेः तण्डुलः पच्यते इत्यादौ कर्मार्थक तेङश्च अर्थः इति। अपरञ्च मतं वर्तते फलानुकूलः व्यापारः धात्वर्थो भवति, परन्तु व्यापारानुकूला या कृतिः वर्तते आत्मनिष्ठा सा तु आख्यातार्थः इति नव्य नैयायिकमतं नव्य मीमांसकमतं च वर्तते। एतत् मतत्रयमपि अस्माकं नाभिमतम् इति अनेन मंजूषा ग्रंथेन फलानुकूलो यत्नसहितो व्यापारो धात्वर्थः इति ग्रंथेन स्पष्टतः ज्ञायते इति एतानि मतानि निराक्रियन्ते इत्यपि भवद्भिः भावनीयम्। तत्र भूषणसारे कौण्डभट्टेन फलव्यापारयोः धातुः इति फलव्यापारयोः धातोः शक्तिः अंगीकृता फले व्यापारे च। नाम इदं भवद्भिः ज्ञातव्यं धातोः फलमप्यर्थः व्यापारोप्यर्थः। अतः इतः प्राक् यानि मतानि मया उक्तानि तानि मतानि अस्माकं नाभिमतानि इति भवद्भिः ज्ञातव्यम् इति मया उक्तं किल। अत्र भूषणसारकारस्य कौण्डभट्टस्य नागेशस्यापि किञ्चित् तत्र मतभेदः वर्तते इत्यपि भवद्भिः मन्तव्यं। तत्र फलव्यापारयोः धातुः इत्युक्तत्वात् भूषणसारे फले व्यापारे च धातोः पृथक् शक्तिः वर्तते इति तत्र सूचितं। प्रस्तुतग्रन्थे नागेशभट्टेन तु एकैव शक्तिः फलविशिष्टव्यापारे व्यापारविशिष्टफले च एका शक्तिः अंगीकृता, पृथक् शक्तिः नाङ्गीकृता। नाम विशिष्टे एका शक्तिः इत्युक्तौ विशिष्टे शक्तिः इति भवद्भिः स्वीकर्तव्यं। यतः मया फलविशिष्टव्यापारे व्यापारविशिष्टफले च शक्तिः इति मया उच्यते। तत्र कर्तृप्रत्यय समव्यवहारे फलविशिष्टव्यापारे शक्तिः इति स्वीकर्तव्यं, कर्मप्रत्यय समव्यवहारे व्यापारविशिष्टफले च शक्तिः इति भवद्भिः स्वीकर्तव्यं। कुतः कर्तृप्रत्यय समव्यवहारे व्यापारप्राधान्यं, कर्मप्रत्यय समव्यवहारे फलस्य प्राधान्यं वर्तते। अतः विशिष्टे शक्तिः इति कृत्वा एका शक्तिः नागेशभट्टानां मते, कौण्डभट्टानां मते तु फले व्यापारे च पृथक् शक्तिः इति ईषत् मतभेदः वर्तते। तावन्मात्रं फलव्यापारयोः धातोः शक्तौ तु अभिप्रायभेद एव वैयाकरणानां नास्ति इति भवद्भिः ज्ञातव्यम्।
तत्र फलत्वं नाम किम् इति तत्र प्रतिपादितं वर्तते। कर्तृप्रत्यय समभिव्याहारे तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारतावत्वम् इति। तत्र चैत्रस्तण्डुलं पचति चत्र पचधातोः विक्लित्तिः अर्थः इति मया उक्तं किल, तत्र समन्वयः क्रियते। अयं कर्तृप्रत्यय समभिव्याहारः। अतः कर्तृप्रत्यय समभिव्याहारे तद्धात्वर्थजन्यत्वे सति, तद्धात्वर्थः कः? विक्लित्यनुकूल व्यापारः, विक्लित्यनुकूल अधिश्रयणादि अधश्रयणाद्यन्त व्यापारः यः वर्तते तादृश व्यापारजन्यत्वं विक्लिप्तौ वर्तते। अतः तद्धात्वर्थजन्यत्वं वर्तते। एवं व्यापारः विशेषीभूतः फलं विशेषणमिति कृत्वा तद्धात्वर्थनिष्ठ विशेष्यता निरूपित तद्धात्वर्थ व्यापारनिष्ठ विशेष्यता निरूपित प्रकारतावत्वं च फले वर्तते इति कृत्वा तत्र फललक्षणस्य समन्वयः भवति। अतः विक्लित्तिः फलं भवितुमर्हति। एवं व्यापारः धात्वर्थः इत्यत्र भूवादयो धातवः इति सूत्रस्थं भाष्यं प्रमाणम्। तत्र क्रियावचनः धातुः इत्युक्त्वा का नाम क्रिया? ईहा। का नाम ईहा? चेष्टा। का नाम चेष्टा? व्यापारः। इत्यादि रीत्या व्यापारस्य धात्वर्थत्वं स्पष्टतः गम्यते अस्मिन् भाष्ये, भूवादिसूत्रस्थ भाष्ये। अत्र फलानुकूलः यत्नसहितः व्यापारः धात्वर्थः इति सिद्धान्तः इत्युक्तम्। तत्र सिद्धान्तः इति कथनस्य अभिप्रायः कर्तृप्रत्यय समव्यवहारे अथवा कर्मप्रत्यय समव्यवहारे भवति। परन्तु कर्मकर्तरि तण्डुलः पच्यते स्वयमेव इति कर्मकर्तरि तत्र फलमेव धात्वर्थः इति अस्माभिरपि अङ्गीक्रियते। निवृत्तप्रेषणपक्षः सः। व्यापारस्य धात्वर्थत्वं नास्ति। अतः अयं सिद्धान्तः कर्मकर्तरि यः प्रयोगः तद्भिन्नविषयकः इति अस्माभिः मन्तव्यम्। इदानीं फलव्यापारौ धात्वर्थौ इति विषयः निरूपितः। धातोः फलमप्यर्थः व्यापारोप्यर्थः इति। परन्तु दीक्षितानां मते नागेशोपाध्यायानां मते च ईषद्वैलक्षण्यमपि मया प्रदर्शितम्। तत्र पृथक्शक्तिवादिनः दीक्षितादयः, विशिष्टशक्तिवादिनः नागेशोपाध्यायाः, एवञ्च धातोः फलव्यापारवाचकत्वविषये मतभेदस्तु नास्ति। फलव्यापार उभयं धात्वर्थः इति वर्तते। परन्तु मण्डनमिश्राणां मते धातुप्रकृतिक आख्यातान्ते नाम चैत्रस्तण्डुलं पचति इत्यादि प्रयोगे कृदन्तेव धातुप्रकृतिक कृदन्तेव नाम चैत्रस्य पाकः इत्यादि कृदन्तेव फलव्यापारयोः उभयोरपि भानम् इत्यत्र मण्डनमिश्राणामपि विप्रतिपत्तिः नास्ति। तेपि अङ्गीकुर्वन्ति। परन्तु तयोः फलव्यापारयोः मध्ये फलमेव धात्वर्थः व्यापारस्तु प्रत्ययार्थः इति तेषां मतम्।
चैत्रस्तण्डुलं पचति इत्यत्र पच धातोः विक्लित्तिरेव अर्थः। तदनुकूल अधिश्रयणाद्यधश्रयणान्तव्यापारः आख्यातार्थः इति मण्डनमिश्राणां मतम्। अतएव धातोः नानार्थकत्वापत्तिः नास्ति इति ते वदन्ति। यदि धातोः फले व्यापारे च शक्तिः अंगीक्रियते तर्हि धातोः नानार्थकत्वं स्यादिति। सः दोषः मण्डनमिश्राणां मते नास्ति इति ते वदन्ति। अपि च चैत्रस्तण्डुलं पचति इत्यत्र चैत्रकर्तृकः तण्डुलकर्मकः विक्लित्यनुकूलव्यापारः इति शाब्दबोधः जायते। व्यापार मुख्य विशेषक शाब्दबोधः जायते। प्रकृति प्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यमिति सिद्धान्तः वर्तते। यदि व्यापारः प्रत्ययार्थः स्यात् तर्हि प्रत्ययार्थ व्यापार मुख्य विशेषक शाब्दबोधः अंगीकर्तुं शक्यते। अतः अवश्यं व्यापारः प्रत्ययार्थ एव इति वक्तव्यमिति मण्डनमिश्राः वदन्ति। अतएव घयर्ध व्यापारान्वयात् नाम कुर्दन्तेपि प्रत्ययस्य व्यापारः अर्थः इत्युक्तं किल। ओदनस्य पाकः इत्यत्र ओदन शब्दात् कर्तृकर्मणोः कृति इति कर्मणि षष्ठी प्रवर्तते। तत्र कर्मपरः ओदन शब्दः। पाकः इत्यत्र पच धातोः भावार्धे घञ् प्रत्ययः कृतः पाकः इति रूपं भवति। तत्र कृत् प्रत्ययस्य व्यापारार्थकत्वात् कारकाणाञ्च क्रियान्वयात् कर्मरूपकारकस्य ओदनात्मक कर्म स्वरूप कारकस्य क्रियान्वयात् घयर्ध व्यापारे कर्मणः अन्वयः वर्तते। तद्वाचकात् कर्तृकर्मणोः कृति इति षष्ठी संगच्छते। तत्र एतादृश कृत्प्रत्ययानां कारकवाचकत्वं भावनावाचकत्वम् उभयं स्वीकर्तव्यम् इति ते वदन्ति। तत्र पक्वस्तण्डुलः इति प्रयोगः वर्तते। पक्वः तण्डुलः इति सामानाधिकरण्येन प्रयोगः। अतः तत्र निष्ठाप्रत्ययस्य कृत्प्रत्ययस्य कारकवाचकत्वं कर्मवाचकत्वं स्वीकर्तव्यम्। एवं ओदनस्य पाचकः इति वैयधिकरण्येन प्रयोगः वर्तते। तत्र ण्वुल् रूप कृत्प्रत्ययस्य भावनावाचकत्वं स्वीकर्तव्यम्। एवमेव ओदनस्य पाकः इत्यत्रापि घञ् प्रत्ययस्य भावनावाचकत्वं स्वीकर्तव्यं कर्तृकर्मणोः कृति इति षष्ठ्युपपत्तये इति मण्डनमिश्राणां मतं वर्तते। किं तत् मतं? फलं धात्वर्थः व्यापारस्तु प्रत्ययार्थः इति। फलं धात्वर्थः व्यापारः आख्यातार्थः इति वदतां मण्डनमिश्राणां मते इदानीं दोषाः प्रदर्श्यन्ते। व्यापारस्य प्रत्ययार्थत्वे लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रविरोधः प्रसज्यते। लकाराः सकर्मकधातुभ्यः कर्मणि कर्तरि च स्युः अकर्मकधातुभ्यः भावे कर्तरि च स्युः इति तस्य सूत्रस्य अर्थः। अयुभोः लकाराः नाम आख्यातप्रत्ययाः कर्मणि कर्तरि विधीयन्ते किल, व्यापारार्थे विधीयन्ते वा? व्यापारस्य प्रत्ययार्थत्वं वदतां मण्डनमिश्राणां मते पाणिनिसूत्रविरोधः प्रसज्यते इति एकः विषयः। अपि च पचति, पचते, पक्ष्यति, पक्ववान्
पाकः, पाचकः इत्यादयः अनेके प्रयोगाः वर्तन्ते। तत्र सर्वत्रापि धातुः एकः पच धातुः। एकस्य पच धातोः व्यापारे शक्तिकल्पनायाम् अत्यन्तं लाघवं वर्तते। तत्र दृश्यमानानाम् अनेक प्रत्ययानां व्यापारे शक्तिकल्पनायां गौरवं वर्तते। अतः व्यापारः प्रत्ययार्थः इति वदतां मण्डनमिश्राणां मते गौरवं द्वितीयो दोषः। अपि च व्यापारः प्रत्ययार्थः इति वदन्ति मण्डनमिश्राः। तर्हि गच्छति पचति इत्यत्र फूत्कारादि व्यापारप्रतीतिः जायते, सत्यं भवतु। नाम गच्छति इत्यत्र तत्रापि आख्यातप्रत्ययः वर्तते, तत्र फूत्कारादि प्रतीतिः कुतो न जायते? फूत्कारादि प्रतीतिः स्यात्। तद्वारणाय मण्डनमिश्रैः किं वक्तव्यं? विक्लित्यनुकूल फूत्कारादि प्रतीतौ पत्यादि संहिव्याहारः कारणमिति वक्तव्यम्। अपरं गौरवं दोषः। फूत्कारादि प्रतीतौ, फूत्कारादि व्यापार प्रतीतौ पत्यादि संहिव्याहारः कारणमिति यदि भवन्तः वदन्ति, तर्हि पत्यादीनामेव सः अर्थः इति कुतो न वदन्ति भवन्तः? अपि च मण्डनमिश्राणां मते सकर्मकत्व अकर्मकत्व व्यवहारस्य उच्छेदापत्तिः अपरः दोषः। स्वार्थ फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वं, स्वार्थ फल समानाधिकरण व्यापारवाचकत्वम् अकर्मकत्वम् इति परिष्कारः वर्तते। स्वपदेन धातुः स्वीकर्तव्यः। पचति इत्यत्र मया समन्वयः क्रियते, पच धातुः सकर्मकः। तत्र स्वपदेन पच धातुः स्वीक्रियते। स्वार्थः यत् फलं विक्लित्तिः, विक्लित्तिः तण्डुले वर्तते, तदनुकूल फूत्कारादि व्यापारः चैत्रे वर्तते। अतः अनयोः फलव्यापारयोः एकव्यक्तिवृत्तित्वं नास्ति। अतः स्वार्थ फल व्यधिकरणम् इदं व्यापार शब्द वाच्यम् अथवा स्वार्थ फल व्यधिकरणः व्यापारः भवति। स्वार्थ फल व्यधिकरण व्यापारवाचकत्वात् पच धातोः सकर्मकत्वं भवति। परन्तु अस्ति भवति इत्यादौ धात्वर्थः सत्ता उत्पत्तिर्वा तत्र तस्यैव फलस्य साध्यत्वेन विवक्षायां व्यापारत्वव्यवहारः। एवञ्च तत्र फलव्यापारयोः एकव्यक्तिवृत्तित्वात् स्वार्थ फल समानाधिकरण व्यापारवाचकत्वं तत्र वर्तते इति कृत्वा अस्यादेः अकर्मकत्वं भवति। एतादृश सकर्मकत्व अकर्मकत्व व्यवहारस्य उच्छेदः स्यात् मण्डनमिश्राणां मते इति अपरो दोषः। मण्डनमिश्राणां मते सकर्मकत्व अकर्मकत्व व्यवहारस्य उच्छेदः स्यादित्युक्तं किल। इदानीं मण्डनमिश्रमतेपि नायं दोषः इति पूर्वपक्षः क्रियते। स्वयुक्त प्रत्ययार्थ व्यापार विधिकरण फलवाचकत्वं सकर्मकत्वम् इति ते वदन्ति। स्वपदेन धातुः स्वीक्रियते, धातुयुक्तः यः प्रत्ययः तदर्थः यः व्यापारः तद्व्यधिकरण फलवाचकत्वम् इत्यादि रीत्या। एवञ्च एतादृश सकर्मक धात्वर्थ व्यापारेत्युक्तौ तत्र असंगतिः भवेत्, परन्तु स्वयुक्त प्रत्ययार्थ व्यापारे इत्यादिना उक्तौ असंगतिः नास्ति किल। तत्र व्यापारतावच्छेदक संबंधेन व्यापारानधिकरणत्वं विवक्षणीयं भवति। अतएव घटं जानाति इत्यादौ
ज्ञानरूपफलस्य विषयतासम्बन्धेन घटे सत्वं ज्ञानरूपव्यापारस्य समवायसम्बन्धेन चैत्रे सत्वम् इति कृत्वा तयोः वैयधिकरण्यं वर्तते इति कृत्वा तत्रापि सकर्मकत्वं स्वस्थं भवति। अस्त्यादौ सत्तारूपफलस्यैव प्रतीतिः वर्तते भवति इत्यादौ उत्पत्तिरूपफलस्यैव प्रतीतिः वर्तते क्रियायाः प्रतीतिः कथम् इत्युक्तौ तस्यैव फलस्य भाव्यत्वेन विवक्षायां व्यापारत्वं वर्तते इति शास्त्रे उच्यते। तयोः फलव्यापारयोः एकाधिकरणवृत्तित्वात् अकर्मकत्वमपि उपपाद्यते। घटं भावयति इत्यादौ तु उत्पत्त्यनुकूलव्यापारः अर्थः, तत्र उत्पत्तिः फलं तदनुकूलव्यापारः व्यापारत्वेन अभिधीयते। तत्र सकर्मकत्वमेव भावी इति निजन्तस्य वर्तते। अतः मण्डनमिश्रमतेऽपि न दोषः इति पूर्वपक्षः। मण्डनमिश्राणां मतम् इदानीं निराक्रियते। अभिधान अनभिधान व्यवस्थायाः उच्छेदापत्तिः दोषः इति। यतः इदानीं मण्डनमिश्रैः किमुक्तं, प्रत्ययार्थः व्यापारः इत्युक्तं। तत्र प्रत्ययार्थत्वं कर्तुरपि नास्ति कर्मणोऽपि नास्ति। कर्तुः अभिधानं नास्ति, कर्मणः अभिधानं नास्ति। अनभिहिते कर्तरि तृतीया भवति चैत्रेण तण्डुलः पच्यते इति। अभिहिते कर्तरि तृतीया न भवति, प्रथमा भवति, चैत्रः तण्डुलं पचति इति। एवमेव अनभिहिते कर्मणि द्वितीया भवति, तण्डुलं पचति इति। अभिहिते कर्मणि प्रथमैव भवति, तण्डुलः पच्यते इति। अयि भोः, इदानीं प्रत्ययेन कर्मापि नाभिधीयते कर्तापि नाभिधीयते, सर्वदा अनभिधानमेव तेषां तयोः। अतः चैत्रेण तण्डुलः पच्यते इत्यत्र यथा कर्तुः अनभिधानात् भवद्भिः तृतीया उच्यते, एवमेव चैत्रः तण्डुलं पचति इत्यत्रापि कर्तुः अनभिधानात् तृतीया कुतो न भवति। अयं दोषः मण्डनमिश्राणां मते। अयि भोः, व्यापारेण कर्तुः आक्षेपः, फलेन च कर्मणः आक्षेपः। अतः आक्षेप अनाक्षेपाभ्यां तयोः अभिधान अनभिधान व्यवस्था अस्माभिः उच्यते इति यद्युच्यते, तदानीं भोः जात्याक्षिप्तव्यक्तेः यथा प्राधान्यम् एवमेव आक्षिप्तस्य कर्तुः कर्मणश्च प्राधान्यं स्यात्। क्रियाप्रधानमाख्यातमिति यास्कग्रन्थेन विरोधः स्यात् इति मण्डनमिश्राणां मते एते दोषाः वर्तन्ते। एवं मण्डनमिश्राणां मते अन्ये दोषाः अपि इदानीं प्रदर्श्यन्ते। भावार्थे विहितानां कृत्प्रत्ययानां व्यापारवाचकत्वम् अस्ति वा न वा इति प्रष्टव्यम्। व्यापारवाचकत्वं नास्ति चेत् तदा किं भवति? ग्रामो गमनवान् इति प्रयोगापत्तिः। गमनं नाम किं? तत्र लिट् प्रत्ययः अस्ति, कृत्प्रत्ययः अस्ति। गमनम् इत्यत्र तस्य व्यापारः अर्थः नास्ति, धातोः फलमात्रमर्थः, उत्तरदेशसंयोगः, सः ग्राम्ये वर्तते। अतः ग्रामो गमनवान् इति प्रयोगापत्तिः। व्यापारवाचकत्वे तु अयं दोषः नास्ति। धातोः व्यापारवाचकत्वे तु अथवा मण्डनमिश्राणां मते यदि कृत्प्रत्ययस्य व्यापारवाचकत्वं वर्तते, व्यापारः ग्राम्ये नास्ति इति कृत्वा न दोषः, परन्तु व्यापार अवाचकत्वपक्षे अयं दोषः। एवं व्यापार अवाचकत्वपक्षे व्यापारविगमे नाम व्यापारे नष्टे सति फलसत्वदशायां पाको विद्यते इति प्रयोगापत्तिः, फलस्य विद्यमानत्वात्। एवं व्यापारे नष्टे सति फलसत्वदशायां पाको अभूत् इति प्रयोगानापत्तिः।
पाकस्य विद्यमानत्वात्। एवं गमनजन्य संयोगाश्रयः ग्रामः इति शाब्दबोधानापत्तिः व्यापारस्य धातोः अवाच्यत्वात्। एवं व्यापार अवाचकत्वपक्षः नैव स्वीकर्तुं शक्यते। यदि व्यापारः कृत्प्रत्ययानां वाच्यः भवति इति भवद्भिरुच्यते तदानीं चैत्रस्य पाकः इत्यत्र घञ् प्रत्ययेन कर्तुरभिधानात् कर्तृकर्मणोः कृति इति षष्ठी कथं वा भवितुमर्हति? अनभिहिते कर्तरिकर्मणि च किल कृत्प्रत्यययोगे तेन सूत्रेण षष्ठी विहिता। अतः एते दोषाः नाम फलमेव धात्वर्थः व्यापारस्तु प्रत्ययार्थः इति मण्डनमिश्राणां मते एते दोषाः वर्तन्ते। एवं मण्डनमिश्राणां मते नाम फलमेव धात्वर्थः व्यापारस्तु प्रत्ययार्थः इति मण्डनमिश्राणां मते अन्ये दोषाः इदानीं मया उच्यन्ते। व्यापारस्य प्रत्ययवाच्यत्वपक्षे गुरुः शिष्याभ्यां पाचयति इत्यत्र शिष्याभ्यामिति द्विवचन अनापत्तिः दोषः। तत्र निजन्तस्थलं तत् निच् प्रत्ययस्य प्रयोजकव्यापारः अर्थः हेतुमति च इति सूत्रेण विधानात् आख्यातस्य अर्थः प्रयोज्यव्यापारः। इदानीम् आख्यातार्थसंख्यायाः कुत्र अन्वयः? स्ववाचक आख्यातार्थव्यापारान्वयिनी अन्वयः। स्वम् आख्यातप्रत्ययः, स्वं संख्या आख्यातार्थसंख्या, स्ववाचकम् इत्युक्तौ आख्यातप्रत्ययः, तदर्थः व्यापारः प्रकृते प्रयोज्यव्यापारः, तदन्वयिनी। प्रयोज्य व्यापारः कुत्र अन्वयति? प्रयोज्ये अन्वयति। तदन्वयिनी प्रयोज्ये आख्यातार्थसंख्यायाः एकत्वसंख्यायाः अन्वयः। तदानीं किं भवति? शिष्याभ्याम् इति द्विवचनं कथं वा भवेत्? एवं शिष्याभ्याम् इति द्विवचनानुरोधेन पाचयति इत्यत्रापि द्विवचनापत्तिः दोषः। एवं गुरुशब्दात् तृतीयापत्तिः दोषः। गुरुः शिष्याभ्यां पाचयति इत्यत्र, यतः तत्र आख्यातस्य प्रयोज्यव्यापारः अर्थः। प्रयोज्यव्यापारेण प्रयोज्यव्यापाराश्रयकर्तुः शिष्यस्य अभिधानेपि आक्षेपेपि गुरोः आक्षेपः नास्ति, अभिधानं नास्ति। अतः गुरोरनभिधानात् तस्मात् तृतीयापत्तिः, गुरुशब्दात् तृतीयापत्तिः दोषः। एवं शिष्यशब्दात् तृतीयायाः अनापत्तिः दोषः। तस्य शिष्यस्य प्रयोज्यव्यापारेण आक्षेपात् अभिधानात् प्रथमा विभक्तेः आपत्तिः दोषः। अतः बहवः दोषाः वर्तन्ते मण्डनमिश्राणां मते। फलं धात्वर्थः, फलमात्रं धात्वर्थः, व्यापारस्तु प्रत्ययार्थः इति मण्डनमिश्राणां मते बहवः दोषाः वर्तन्ते। अतः फलव्यापारद्वयं धात्वर्थः इति अवश्यं वक्तव्यम्। तत्रापि फलविशिष्टव्यापारे व्यापारविशिष्टफले च धातोः शक्तिरिति विशिष्टाशक्तिः नागेशभट्टानाम् अभिमत न तु पृथक् शक्तिः इत्यपि भवद्भिः अवश्यं चिन्तनीयम्।